अथ त्रयोदशोऽध्यायः। सूत उवाच। सूत उवाच। सूत उवाच। विदुरस्तीर्थयात्रायाम् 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 मैत्रेयादात्मनो गतिम् मैत्रेयादात्मनो गतिम् मैत्रेयादात्मनो गतिम् ज्ञात्वा गाधास्तिनपुरम् ज्ञात्वा गाधास्तिनपुरम् ज्ञात्वा गाधास्तिनपुरम् तया वाप्तविवित्सितः तया वाप्तविवित्सितः तया वाप्तविवित्सितः यावत कृतवान् प्रश्नान् यावत कृतवान् प्रश्नान् यावत कृतवान् प्रश्नान् क्षत्ता कौशारवाग्रतः क्षत्ता कौशारवाग्रतः क्षत्ता कौशारवाग्रतः जातैकभक्तिर्गोविन्दे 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 तेभ्यश्चोपररामः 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 तम् बन्धुमागतम् दृष्ट्वा तम् बन्धुमागतम् दृष्ट्वा तम् बन्धुमागतम् दृष्ट्वा धर्मपुत्रः सहानुजः धर्मपुत्रः सहानुजः धर्मपुत्रः सहानुजः धृतराष्ट्रो युयुत्सुश्च धृतराष्ट्रो युयुत्सुश्च धृतराष्ट्रो युयुत्सुश्च सूतः शारद्वतः पृथाम् सूतः शारद्वतः पृथाम् सूतः शारद्वतः पृथाम् गान्धारी द्रौपदी ब्रह्मन् गान्धारी द्रौपदी ब्रह्मन् गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी सुभद्रा चोत्तरा कृपी सुभद्रा चोत्तरा कृपी अन्याश्च जामयः पाण्डोः अन्याश्च जामयः पाण्डोः अन्याश्च जामयः पाण्डोः ज्ञातयः ससुता स्त्रियः ज्ञातयः ससुता स्त्रियः ज्ञातयः ससुता स्त्रियः प्रत्युज्जग्मुः प्रहर्षेण प्रत्युज्जग्मुः प्रहर्षेण प्रत्युज्जग्मुः प्रहर्षेण प्राणम् तन्वैवागतम् प्राणम् तन्वैवागतम् प्राणम् तन्वैवागतम् अभिसंगम्य विधिवत् अभिसंगम्य विधिवत् अभिसंगम्य विधिवत् परिष्वङ्गाविवादनैः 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 मुमुचुः प्रेमबाष्पौगम् मुमुचुः प्रेमबाष्पौगम् मुमुचुः प्रेमबाष्पौगम् विरह उत्कण्ठ्यकातराः विरह उत्कण्ठ्यकातराः विरह उत्कण्ठ्यकातराः राजातम् अर्हयाञ्चक्रे राजातम् अर्हयाञ्चक्रे राजातम् अर्हयाञ्चक्रे कृतासनपरिग्रहम् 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 तम् भुक्तवन्तम् विश्रान्तम् तम् भुक्तवन्तम् विश्रान्तम् तम् भुक्तवन्तम् विश्रान्तम् आसीनम् सुखमासने आसीनम् सुखमासने आसीनम् सुखमासने प्रश्रयावनतो राजा प्रश्रयावनतो राजा प्रश्रयावनतो राजा प्राह तेषाम् च शृण्वताम् प्राह तेषाम् च शृण्वताम् प्राह तेषाम् च शृण्वताम् युधिष्ठिर उवाच युधिष्ठिर उवाच युधिष्ठिर उवाच अपि स्मरथ नो युष्मद् अपि स्मरथ नो युष्मद् अपि स्मरथ नो युष्मद् पक्षच्छाया समेधितान् पक्षच्छाया समेधितान् पक्षच्छाया समेधितान् विपद्गणाद्विषाग्न्यादेः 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 मोचिता यत्समातृकाः मोचिता यत्समातृकाः मोचिता यत्समातृकाः कया वृत्त्या वर्तितम् वः कया वृत्त्या वर्तितम् वः कया वृत्त्या वर्तितम् वः। चरद्भिः क्षितिमण्डलम् चरद्भिः क्षितिमण्डलम् चरद्भिः क्षितिमण्डलम्। तीर्थानि क्षेत्रमुख्यानि तीर्थानि क्षेत्रमुख्यानि तीर्थानि क्षेत्रमुख्यानि सेवितानीह भूतले सेवितानीह भूतले सेवितानीह भूतले। भवद्विदा भागवताः भवद्विदा भागवताः भवद्विदा भागवताः। तीर्थभूता स्वयं विभो तीर्थभूता स्वयं विभो तीर्थभूता स्वयं विभो। तीर्थे कुर्वन्ति तीर्थानि तीर्थे कुर्वन्ति तीर्थानि तीर्थे कुर्वन्ति तीर्थानि। स्वान्तस्तेन गदाभृताम् स्वान्तस्तेन गदाभृताम् स्वान्तस्तेन गदाभृताम्। अभिनः सुहृदस्ताद अभिनः सुहृदस्ताद अभिनः सुहृदस्ताद। बान्धवाः कृष्णदेवताः बान्धवाः कृष्णदेवताः बान्धवाः कृष्णदेवताः। दृष्टा श्रुता वा यदवः दृष्टा श्रुता वा यदवः दृष्टा श्रुता वा यदवः। स्वपुर्यां सुखमासते स्वपुर्यां सुखमासते स्वपुर्यां सुखमासते। इत्युक्तो धर्मराजेन इत्युक्तो धर्मराजेन इत्युक्तो धर्मराजेन। सर्वं तत्समवर्णयत् सर्वं तत्समवर्णयत् सर्वं तत्समवर्णयत्। यथानुभूतं क्रमशो यथानुभूतं क्रमशो यथानुभूतं क्रमशो। विना यदुकुलक्षयम् विना यदुकुलक्षयम् विना यदुकुलक्षयम्। नन्वप्रियं दुर्विषहम् नन्वप्रियं दुर्विषहम् नन्वप्रियं दुर्विषहम्। नृणां स्वयमुपस्थितम् नृणां स्वयमुपस्थितम् नृणां स्वयमुपस्थितम्। नावेदयत्स करुणो दुक् नावेदयत्स करुणो दुक् नावेदयत्स करुणो दुःखितान् द्रष्टुमक्षमः कितान् द्रष्टुमक्षमः कितान् द्रष्टुमक्षमः। कञ्चित् कालम् अथावात्सीत् कञ्चित् कालम् अथावात्सीत् कञ्चित् कालम् अथावात्सीत्। सत्कृतो देववत्सुकम् सत्कृतो देववत्सुकम् सत्कृतो देववत्सुकम्। भ्रातुः ज्येष्ठस्य श्रेयस्कृत् भ्रातुः ज्येष्ठस्य श्रेयस्कृत् भ्रातुः ज्येष्ठस्य श्रेयस्कृत्। सर्वेषां प्रीतिमावहन् सर्वेषां प्रीतिमावहन् सर्वेषां प्रीतिमावहन्। अबिभ्रदर्यमादण्डम् अबिभ्रदर्यमादण्डम् अबिभ्रदर्यमादण्डम्। यथावद् अघकारिषु यथावद् अघकारिषु यथावद् अघकारिषु। यावद्दधार शूद्रत्वम् यावद्दधार शूद्रत्वम् यावद्दधार शूद्रत्वम्। शापाद्वर्षशतं यमः शापाद्वर्षशतं यमः शापाद्वर्षशतं यमः। युधिष्ठिरो लब्धराज्यो युधिष्ठिरो लब्धराज्यो युधिष्ठिरो लब्धराज्यो। दृष्ट्वा पौत्रं कुलन्धरम् दृष्ट्वा पौत्रं कुलन्धरम् दृष्ट्वा पौत्रं कुलन्धरम्। भ्रातृभिः लोकपालाबैः भ्रातृभिः लोकपालाबैः भ्रातृभिः लोकपालाबैः। मुमुदे परया श्रिया मुमुदे परया श्रिया मुमुदे परया श्रिया। एवं गृहेषु सक्तानाम् एवं गृहेषु सक्तानाम् एवं गृहेषु सक्तानाम्। प्रमत्तानां तदीहया प्रमत्तानां तदीहया प्रमत्तानां तदीहया। अत्यक्रामदविज्ञातः अत्यक्रामदविज्ञातः अत्यक्रामदविज्ञातः। कालः परमदुस्तरः कालः परमदुस्तरः। कालः परमदुस्तरः। विदुरस्तदभिप्रेत्य। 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 धृतराष्ट्रम् अभाषत। धृतराष्ट्रम् अभाषत। धृतराष्ट्रम् अभाषत। राजन् निर्गम्यताम् शीघ्रम्। राजन् निर्गम्यताम् शीघ्रम्। राजन् निर्गम्यताम् शीघ्रम्। पश्येदम् भयमागतम्। पश्येदम् भयमागतम्। पश्येदम् भयमागतम्। प्रतिक्रियानयस्येह। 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 कुतश्चित् कर्हिचित् प्रभो। कुतश्चित् कर्हिचित् प्रभो। कुतश्चित् कर्हिचित् प्रभो। स एव भगवान् कालः। स एव भगवान् कालः। स एव भगवान् कालः। सर्वेषाम् नः समागतः। सर्वेषाम् नः समागतः। सर्वेषाम् नः समागतः। येन चैवाभिपन्नोऽयम्। येन चैवाभिपन्नोऽयम्। येन चैवाभिपन्नोऽयम्। प्राणैः प्रियतमैरपि। प्राणैः प्रियतमैरपि। प्राणैः प्रियतमैरपि। जनः सद्यो वियुज्येत। जनः सद्यो वियुज्येत। जनः सद्यो वियुज्येत। किमुतान्यैर्धनादिभिः। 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 पितृभ्रातृसुहृत्पुत्रा। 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 हतास्ते विगतम् वयः। हतास्ते विगतम् वयः। हतास्ते विगतम् वयः। आत्मा च जरया ग्रस्तः। आत्मा च जरया ग्रस्तः। आत्मा च जरया ग्रस्तः। परगेहमुपाससे। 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 अहो महीयसी जन्तोः। अहो महीयसी जन्तोः। अहो महीयसी जन्तोः। जीविताशयया भवान्। जीविताशयया भवान्। जीविताशयया भवान्। भीमापवर्जितम् पिण्डम्। भीमापवर्जितम् पिण्डम्। भीमापवर्जितम् पिण्डम्। आदत्ते गृहपालवत्। आदत्ते गृहपालवत्। आदत्ते गृहपालवत्। अग्निर्निसृष्टो दत्तश्च। अग्निर्निसृष्टो दत्तश्च। अग्निर्निसृष्टो दत्तश्च। गरोदाराश्च दूषिताः। गरोदाराश्च दूषिताः। गरोदाराश्च दूषिताः। हृतं क्षेत्रम् धनम् येषाम्। हृतं क्षेत्रम् धनम् येषाम्। हृतं क्षेत्रम् धनम् येषाम्। तद्दत्तैः असुभिः कियत्। तद्दत्तैः असुभिः कियत्। तद्दत्तैः असुभिः कियत्। तस्यापि तव देहोऽयम्। तस्यापि तव देहोऽयम्। तस्यापि तव देहोऽयम्। कृपणस्य जिजीविषोः। कृपणस्य जिजीविषोः। कृपणस्य जिजीविषोः। परैत्यनिच्छतो जीर्णो। परैत्यनिच्छतो जीर्णो। परैत्यनिच्छतो जीर्णो। जरया वाससीव। जरया वाससीव। जरया वाससीव। गतस्वार्थम् इमम् देहम्। गतस्वार्थम् इमम् देहम्। गतस्वार्थम् इमम् देहम्। विरक्तो मुक्तबन्धनः। विरक्तो मुक्तबन्धनः। विरक्तो मुक्तबन्धनः। अविज्ञातगतिर्जह्यात्। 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 स वै धीर उदाहृतः। स वै धीर उदाहृतः। स वै धीर उदाहृतः। यस्वकात् परतो वेह। यस्वकात् परतो वेह। यस्वकात् परतो वेह। जात निर्वेदात्मवान्। जात निर्वेदात्मवान्। जात निर्वेदात्मवान्। हृदि कृत्वा हरिं गेहात्। हृदि कृत्वा हरिं गेहात्। हृदि कृत्वा हरिं गेहात् प्रव्रजेत् स नरोत्तमः। प्रव्रजेत् स नरोत्तमः। प्रव्रजेत् स नरोत्तमः। अतोदीचीं दिशं यातु। अतोदीचीं दिशं यातु। अतोदीचीं दिशं यातु। स्वैरज्ञातगतिर्भवान्। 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 इतोर्वाक् प्रायशः कालः। इतोर्वाक् प्रायशः कालः। इतोर्वाक् प्रायशः कालः। पुंसां गुणविकर्षणः। पुंसां गुणविकर्षणः। पुंसां गुणविकर्षणः। एवं राजा विदुरेणानुजेन। एवं राजा विदुरेणानुजेन। एवं राजा विदुरेणानुजेन। प्रज्ञाचक्षुः बोधित आजमीडः। प्रज्ञाचक्षुः बोधित आजमीडः। प्रज्ञाचक्षुः बोधित आजमीडः। चित्वा स्वेषु स्नेहपाशान् द्रडिम्नो। चित्वा स्वेषु स्नेहपाशान् द्रडिम्नो। चित्वा स्वेषु स्नेहपाशान् द्रडिम्नो। निश्चक्राम भ्रातृसन्दर्शिताध्वाम्। निश्चक्राम भ्रातृसन्दर्शिताध्वाम्। निश्चक्राम भ्रातृसन्दर्शिताध्वाम्। पतिं प्रयान्तम् सुबलस्य पुत्री। पतिं प्रयान्तम् सुबलस्य पुत्री। पतिं प्रयान्तम् सुबलस्य पुत्री। पतिव्रता चानुजगामसाध्वी। पतिव्रता चानुजगामसाध्वी। पतिव्रता चानुजगामसाध्वी। हिमालयं न्यस्तदण्डप्रहर्षम्। हिमालयं न्यस्तदण्डप्रहर्षम्। हिमालयं न्यस्तदण्डप्रहर्षम्। मनस्विनामिव सत्सम्प्रहारः। मनस्विनामिव सत्सम्प्रहारः। मनस्विनामिव सत्सम्प्रहारः। अजातशत्रुः कृतमैत्रो हुताग्निः। अजातशत्रुः कृतमैत्रो हुताग्निः। अजातशत्रुः कृतमैत्रो हुताग्निः। विप्रान्नत्वा तिलगो भूमिरुक्मैः। विप्रान्नत्वा तिलगो भूमिरुक्मैः। विप्रान्नत्वा तिलगो भूमिरुक्मैः। गृहं प्रविष्टो गुरुवन्दनाय। गृहं प्रविष्टो गुरुवन्दनाय। गृहं प्रविष्टो गुरुवन्दनाय। न चापश्यत् पितरौ सौबलीं च। न चापश्यत् पितरौ सौबलीं च। न चापश्यत् पितरौ सौबलीं च। तत्र सञ्जयम् आसीनम्। तत्र सञ्जयम् आसीनम्। तत्र सञ्जयम् आसीनम्। पप्रच्चोद्विग्नमानसः। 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 गावल्गणे क्व नस्तातो। गावल्गणे क्व नस्तातो। गावल्गणे क्व नस्तातो। वृद्धो हीनश्च नेत्रयोः। वृद्धो हीनश्च नेत्रयोः। वृद्धो हीनश्च नेत्रयोः। अम्बा च हतपुत्रार्ता। अम्बा च हतपुत्रार्ता। अम्बा च हतपुत्रार्ता। पितृव्यः क्व गतः सुहृत्। पितृव्यः क्व गतः सुहृत्। पितृव्यः क्व गतः सुहृत्। अपि मयि अकृतप्रज्ञे। अपि मयि अकृतप्रज्ञे। अपि मयि अकृतप्रज्ञे। हतबन्धुः स भार्यया। हतबन्धुः स भार्यया। हतबन्धुः स भार्यया। आशंसमानः शमलम्। आशंसमानः शमलम्। आशंसमानः शमलम्। गङ्गायां दुःखितोपतत्। गङ्गायां दुःखितोपतत्। गङ्गायां दुःखितोपतत्। पितर्युपरते पाण्डौ। पितर्युपरते पाण्डौ। पितर्युपरते पाण्डौ। सर्वान्न सुहृदस्तिषून्। सर्वान्न सुहृदस्तिषून्। सर्वान्न सुहृदस्तिषून्। अरक्षतां व्यसनतः पितृव्यौ। अरक्षतां व्यसनतः पितृव्यौ। अरक्षतां व्यसनतः पितृव्यौ। क्व गतावितः। क्व गतावितः। क्व गतावितः। सूत उवाच। सूत उवाच। सूत उवाच। कृपया स्नेहवैक्लव्यात् कृपया स्नेहवैक्लव्यात् कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः सूतो विरहकर्षितः सूतो विरहकर्षितः आत्मेश्वरम् अचक्षाणो आत्मेश्वरम् अचक्षाणो आत्मेश्वरम् अचक्षाणो न प्रत्याहाति पीडितः न प्रत्याहाति पीडितः न प्रत्याहाति पीडितः विमृज्याश्रूणि पाणिभ्याम् विमृज्याश्रूणि पाणिभ्याम् विमृज्याश्रूणि पाणिभ्याम् विष्टभ्यात्मानमात्मनाम् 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 अजातशत्रुम् प्रत्यूजे अजातशत्रुम् प्रत्यूजे अजातशत्रुम् प्रत्यूजे प्रभोः पादौ अनुस्मरन् प्रभोः पादौ अनुस्मरन् प्रभोः पादौ अनुस्मरन्। सञ्जय उवाच सञ्जय उवाच सञ्जय उवाच नाहं वेदव्यवसितम् नाहं वेदव्यवसितम् नाहं वेदव्यवसितम् पित्रोर्वः कुलनन्दना पित्रोर्वः कुलनन्दना पित्रोर्वः कुलनन्दना गान्धार्या वा महाबाहो गान्धार्या वा महाबाहो गान्धार्या वा महाबाहो मुषितोऽस्मि महात्मभिः मुषितोऽस्मि महात्मभिः मुषितोऽस्मि महात्मभिः अथा जगाम भगवान् अथा जगाम भगवान् अथा जगाम भगवान् नारदः सह तुम्बुरुः नारदः सह तुम्बुरुः नारदः सह तुम्बुरुः प्रत्युत्थायाभिवाद्याः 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 सानुजो अभ्यर्चयन्निव सानुजो अभ्यर्चयन्निव सानुजो अभ्यर्चयन्निव युधिष्ठिर उवाच युधिष्ठिर उवाच युधिष्ठिर उवाच नाहं वेदगतिं पित्रोः नाहं वेदगतिं पित्रोः नाहं वेदगतिं पित्रोः भगवन् क्व गतावितः भगवन् क्व गतावितः भगवन् क्व गतावितः अम्बावाहतपुत्रार्ता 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 क्व गता च तपस्विनी क्व गता च तपस्विनी क्व गता च तपस्विनी कर्णधारैवापारे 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 भगवान् पारदर्शकः भगवान् पारदर्शकः भगवान् पारदर्शकः अता भवाशे भगवान् अता भवाशे भगवान् अता भवाशे भगवान् नारदो मुनिसत्तमः नारदो मुनिसत्तमः नारदो मुनिसत्तमः मा कञ्चन शुचो राजन् मा कञ्चन शुचो राजन् मा कञ्चन शुचो राजन् यदीश्वरवशं जगत् यदीश्वरवशं जगत् यदीश्वरवशं जगत् लोकाः सपालायस्येमे लोकाः सपालायस्येमे लोकाः सपालायस्येमे वहन्ति बलिमीशितुः वहन्ति बलिमीशितुः वहन्ति बलिमीशितुः स संयुनक्ति भूतानि स संयुनक्ति भूतानि स संयुनक्ति भूतानि स एव वियुनक्ति च स एव वियुनक्ति च स एव वियुनक्ति च यथा गावो न सिप्रोताः यथा गावो न सिप्रोताः यथा गावो न सिप्रोताः तन्त्यां बद्धा स्वदामभिः तन्त्यां बद्धा स्वदामभिः तन्त्यां बद्धा स्वदामभिः वाक्तन्त्यां नामभिर्बद्धा वाक्तन्त्यां नामभिर्बद्धा वाक्तन्त्यां नामभिर्बद्धा वहन्ति बलिमीशितुः वहन्ति बलिमीशितुः वहन्ति बलिमीशितुः यथा क्रीडोपस्कराणाम् यथा क्रीडोपस्कराणाम् यथा क्रीडोपस्कराणाम्। संयोगविगमाविह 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 इच्छया क्रीडितु स्याताम् इच्छया क्रीडितु स्याताम् इच्छया क्रीडितु स्याताम् तथैवेषेच्छया नृणाम् तथैवेषेच्छया नृणाम् तथैवेषेच्छया नृणाम् यन्मन्यसे ध्रुवम् लोकम् यन्मन्यसे ध्रुवम् लोकम् यन्मन्यसे ध्रुवम् लोकम् अध्रुवम् वा न चोभयम् अध्रुवम् वा न चोभयम् अध्रुवम् वा न चोभयम् सर्वता न हि शोच्यास्ते सर्वता न हि शोच्यास्ते सर्वता न हि शोच्यास्ते स्नेहादन्यत्र मोहजात् स्नेहादन्यत्र मोहजात् स्नेहादन्यत्र मोहजात् तस्माज्जह्यङ्गवैक्लव्यम् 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 अज्ञानकृतमात्मनः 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 कथं त्वनाताः कृपणा कथं त्वनाताः कृपणा कथं त्वनाताः कृपणा वर्तेरंस्ते च मां विना वर्तेरंस्ते च मां विना वर्तेरंस्ते च मां विना कालकर्म गुणाधीनो कालकर्म गुणाधीनो कालकर्म गुणाधीनो देहोऽयं पाञ्चभौतिकः देहोऽयं पाञ्चभौतिकः देहोऽयं पाञ्चभौतिकः कथम् अन्यांस्तु गोपायेत् कथम् अन्यांस्तु गोपायेत् कथम् अन्यांस्तु गोपायेत् सर्पग्रस्तो यथा परम् सर्पग्रस्तो यथा परम् सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानाम् अहस्तानि सहस्तानाम् अहस्तानि सहस्तानाम् अपदानि चतुष्पदाम् अपदानि चतुष्पदाम् अपदानि चतुष्पदाम् फल्गूनि तत्र महताम् फल्गूनि तत्र महताम् फल्गूनि तत्र महताम् जीवो जीवस्य जीवनम् जीवो जीवस्य जीवनम् जीवो जीवस्य जीवनम् तदिदम् भगवान् राजन् तदिदम् भगवान् राजन् तदिदम् भगवान् राजन् एक आत्मात्मनाम् स्वदृक् एक आत्मात्मनाम् स्वदृक् एक आत्मात्मनाम् स्वदृक् अन्तरोऽनन्तरो भाति अन्तरोऽनन्तरो भाति अन्तरोऽनन्तरो भाति पश्यतम् माययोरुधाम् पश्यतम् माययोरुधाम् पश्यतम् माययोरुधाम् सोऽयमद्य महाराज सोऽयमद्य महाराज सोऽयमद्य महाराज भगवान् भूतभावनः भगवान् भूतभावनः भगवान् भूतभावनः कालरूपोऽवतीर्णोऽस्याम् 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 अभावाय सुरद्विषाम् अभावाय सुरद्विषाम् अभावाय सुरद्विषाम् निष्पादितम् देवकृत्यम् निष्पादितम् देवकृत्यम् निष्पादितम् देवकृत्यम् अवशेषम् प्रतीक्षते अवशेषम् प्रतीक्षते अवशेषम् प्रतीक्षते तावद्यूयम् अवेक्षध्वम् तावद्यूयम् अवेक्षध्वम् तावद्यूयम् अवेक्षध्वम् भवेद्यावदिहेश्वरः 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 धृतराष्ट्रः भ्रात्रा धृतराष्ट्रः भ्रात्रा धृतराष्ट्रः भ्रात्रा गान्धार्या च स्वभार्यया गान्धार्या च स्वभार्यया गान्धार्या च स्वभार्यया दक्षिणेन हिमवत दक्षिणेन हिमवत दक्षिणेन हिमवत ऋषीणाम् आश्रमम् गतः ऋषीणाम् आश्रमम् गतः ऋषीणाम् आश्रमम् गतः स्रोतोभिः सप्तभिर्या वै स्रोतोभिः सप्तभिर्या वै स्रोतोभिः सप्तभिर्या वै स्वर्धुनी सप्तधा व्यधात्। स्वर्धुनी सप्तधा व्यधात् स्वर्धुनी सप्तधा व्यधात् सप्तानां प्रीतये नाना सप्तानां प्रीतये नाना सप्तानां प्रीतये नाना सप्तस्रोतः प्रचक्षते सप्तस्रोतः प्रचक्षते सप्तस्रोतः प्रचक्षते स्नात्वानुसवनं तस्मिन् स्नात्वानुसवनं तस्मिन् स्नात्वानुसवनं तस्मिन् हुत्वा चाग्नीन् यथा विधि हुत्वा चाग्नीन् यथा विधि हुत्वा चाग्नीन् यथा विधि अभक्ष उपशान्तात्मा अभक्ष उपशान्तात्मा अभक्ष उपशान्तात्मा सास्ते विगतैषणः सास्ते विगतैषणः सास्ते विगतैषणः जितासनो जितश्वासः जितासनो जितश्वासः जितासनो जितश्वासः प्रत्याहृत षडिन्द्रियः प्रत्याहृत षडिन्द्रियः प्रत्याहृत षडिन्द्रियः हरिभावनया ध्वस्त हरिभावनया ध्वस्त हरिभावनया ध्वस्त रजःसत्त्वतमोमलः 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 विज्ञानात्मनि संयोज्य विज्ञानात्मनि संयोज्य विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतम् क्षेत्रज्ञे प्रविलाप्यतम् क्षेत्रज्ञे प्रविलाप्यतम् ब्रह्मण्यात्मानमाधारे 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 घटाम्बरमिवाम्बरे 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 ध्वस्तमायागुणोदर्को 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 निरुद्धकरणाशयः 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 निवर्तिताखिलाहार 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 आस्ते स्थाणुरिवाचलः आस्ते स्थाणुरिवाचलः आस्ते स्थाणुरिवाचलः तस्यान्तरायो मैवाबूः तस्यान्तरायो मैवाबूः तस्यान्तरायो मैवाबूः सन्न्यस्ताखिलकर्मणः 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 सवाद्यतनाद्राजन् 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 परतः पञ्चमेहनीम् परतः पञ्चमेहनीम् परतः पञ्चमेहनीम् कलेवरं हास्यति स्वम् कलेवरं हास्यति स्वम् कलेवरं हास्यति स्वम् तच्च भस्मी भविष्यति तच्च भस्मी भविष्यति तच्च भस्मी भविष्यति दह्यमानेऽग्निभिर्देहे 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 पत्युः पत्नी सहोटजे पत्युः पत्नी सहोटजे पत्युः पत्नी सहोटजे बहिस्थिता पतिं साध्वी बहिस्थिता पतिं साध्वी बहिस्थिता पतिं साध्वी तमग्निम् अनुवेक्ष्यति तमग्निम् अनुवेक्ष्यति तमग्निम् अनुवेक्ष्यति विदुरस्तु तदाश्चर्यम् विदुरस्तु तदाश्चर्यम् विदुरस्तु तदाश्चर्यम् निशाम्य कुरु नन्दना निशाम्य कुरु नन्दना निशाम्य कुरु नन्दना हर्षशोकयुतस्तस्मात् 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 गन्ता तीर्थनिषेवकः गन्ता तीर्थनिषेवकः गन्ता तीर्थनिषेवकः इत्युक्त्वाधारुहत्स्वर्गम् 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 नारदः सह तुम्बुरुः नारदः सह तुम्बुरुः नारदः सह तुम्बुरुः युधिष्ठिरो वचस्तस्य युधिष्ठिरो वचस्तस्य युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहात्शुचः हृदि कृत्वा जहात्शुचः हृदि कृत्वा जहात्शुचः इति श्रीमद्भागवते। महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे त्रयोदशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणम् गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।